हरिः ओम्। अथ श्रीमद्भागवते महापुराणे दशमस्कन्धे द्वादशोऽध्यायः। श्रीशुक उवाच। क्वचिद्वनाशाय मनो ददद्व्रजात् प्रातः समुत्थाय वयस्य वत्सपान् प्रबोधयन् शृङ्गरवेण चारुणा विनिर्गतो वत्सपुरःसरो हरिः। तेनैव साकं पृथुकाः सहस्रशः स्निग्धा सुशिग्वेत्र विषाण वेणवः स्वान् स्वान् सहस्रो परिसङ्ख्ययान्वितान् वत्सान् पुरस्कृत्य विनिर्ययुर्मुदा कृत्स्नवत्सैरसङ्ख्यातैर्यूथीकृत्य स्ववत्सकान् चारयन्तोर्भलीलाभिर्विजर्हुस्तत्र तत्रः फलप्रवालस्तबक सुमनः पिच्छधातुभिः काचगुञ्जा मणिस्वर्णभूषिता अप्यभूषयन् मुष्णन्तोऽन्योन्यशिक्यादीन् ज्ञाता नाराच्य चिक्षिपुः तत्रत्याश्च पुनर्दूरात् दसन्तश्च पुनर्ददुः यदि दूरं गतः कृष्णो वनशोभेक्षणायतम् अहं पूर्वमिति संस्पृश्य रेमिरे केचिद्वेणुन् वादयन्तो द्मान्तशृङ्गाणि केचन केचिद्भृङ्गैः प्रगायन्तः कूजन्तः कोकिलैः परे विच्छायाभिः प्रधावन्तो गच्छन्तः साधुहंसकैः बकैरुपाविशन्तश्च नृत्यन्तश्च कलापिभिः विकर्षन्तः कीशबालान्नारोहन्तश्च तैर्द्रुमान् विकुर्वन्तश्च तैः साकं प्लवन्तश्च पलाशिषु साकं भेकैर्विलङ्घन्तः सरित्प्रस्रवसम्प्लुताः विहसन्तः प्रतिच्छायाः शपन्तश्च प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं विजर्हुः कृतपुण्यपुञ्जाः यत्पादपांशुर्बहुजन्म कृच्छ्रतो धृतात्मभिर्योगिभिरप्यलभ्यः स एव यदृग्विषयस्वयं स्थितः किं वर्ण्यते दिष्टमतो व्रजौकसाम् अथागनामाभ्यपतन्महासुरस्तेषां सुखक्रीडनवीक्षणाक्षमः नित्यं यदन्तर्निजजीवितेप्सुभिः पीतामृतैरप्यमरैः प्रतीक्ष्यते दृष्ट्वार्भकान् कृष्णमुखानघासुरः कंसानुशिष्टः सबकीबकानुजः अयं तु मे सोदरनाशकृत्तयोर्द्वयोर्ममैनं सबलं हनिष्ये एते यदा मत्सुहृदोऽस्ति लापः कृतास्तदा नष्टसमाव्रजौकसः प्राणे गते वर्ष्मसुखानुचिन्ता प्रजासवः प्राणभृतो हि येते इति व्यवस्या जगरं बृहद्वपुः संयोजनायाम महाद्रिपीवरम् धृत्वाद्भुतं व्यात्तगुहाननं तदा पथि व्यशेत ग्रसनाशया खलः धराधरोष्ठो जलदोत्तरोष्ठो दर्याननान्तो गिरिशृङ्गदंष्ट्रः
ध्वान्तान्तरास्यो विदितात्वजिह्मः ध्वान्तान्तरास्यो विदितात्वजिह्वः परुषानिलश्वासदवेक्षणोष्णः दृष्ट्वा तं तादृशं सर्वे मत्वा वृन्दावनश्रियं व्यात्ताजगरतुण्डेन युत्प्रेक्षन्ते स्म लीलया अहो मित्राणि गदत सत्वकूटं पुरस्थितम् अस्मत्सङ्ग्रसनव्याप्त व्यालतुण्डायतेन वा सत्यमर्ककरारक्त उत्तराहनुवद्घनम् अधराहनुवद्रोधस्तत्प्रतिच्छायया ऋणम् प्रतिस्पर्धेते सृक्विभ्याम् सव्यासव्येन गोदरे तुङ्गशृङ्गालयोप्येतास्तद्दंष्ट्राभिश्च पश्यत आश्रुतायाममार्गोऽयं रसनां प्रतिगर्जति येषामन्तर्गतं ध्वान्तम् एतदप्यन्तराननम् दावोष्णखरवातोऽयं श्वासवद्भाति पश्यत तद्दग्धसत्त्वदुर्गन्धोऽप्यन्तरा मिषगन्धवत् अस्मान् किमत्र ग्रसिता निविष्टान् अयं तथा चेत् बकवद्विनङ्क्ष्यति क्षणादनेनेति बकार्य सन्मुखम् विक्षुब्धसन्तः करताडनैर्ययुः इत्थं मिथो तथ्यमतज्ञ भाषितं श्रुत्वा विचिन्त्येत्यमृषा मृषायते रक्षो विदित्वाखिलभूतरुत्स्थिता स्वानां निरोद्धुं भगवान् मनो ददे तावत् प्रविष्टास्त्वसुरोदरान्तरं परं न गीर्णा शिशवत्सवत्साः प्रतीक्षमाणेन बकारिवेशनम् हतस्वकान्तस्मरणेन रक्षसा तान् वीक्ष्य कृष्णः सकलाभयप्रदो यनन्यनाथान् स्वकरादवच्युतान् दीनांश मृत्योर्जठराग्निघासान् गृणार्दितोदिष्टकृतेन विस्मितः कृत्यं किमत्रास्य खलस्य जीवनं न वा अमीषां च सतां विहिंसनं द्वयं कथं स्यादिति संविचिन्त्य स द्वयं कथं स्यादिति संविचिन्त्यत द्वयं कथं स्यादिति संविचिन्त्यत ज्ञात्वा विषत्तुण्डमशेषदृग्घरिः तदा घनच्छदा देवा भयाद्हाहेति चुक्रुषुः जरुषुर्ये च कंसाद्याः कोणपास्त्वगबान्धवाः तच्छ्रुत्वा भगवान् कृष्णस्त्वव्ययः सार्भवत्सकम् चूर्णीचिकीर्षोरात्मानं तरसा वरुदे गले ततोतिकायस्य निरुद्धमार्गिणो युद्गीर्णदृष्टेर्भ्रमतस्त्वितस्ततः पूर्णेन्तरङ्गे पवनो निरुद्धो मूर्धन् विनिष्पाट्य विनिर्गतो बहिः तेनैव सर्वेषु बहिर्गतेषु प्राणेषु वत्सान् सुहृदः परेतान् दृष्ट्या स्वयोत्थाप्य तदन्वितः पुनर्वक्त्रान् मुकुन्दो भगवान् विनिर्ययौ पीनाहि भोगोत्थितमद्भुतं महत् ज्योतिस्वधाम्ना ज्वलयद्दिशो दश प्रतीक्ष्यखेव स्थितमीश निर्गमम् विवेश तस्मिन् मिषतां दिवौकसाम्
ततोतिरुष्टा स्वकृतो कृतार्हणम् पुष्पैः सुरा अप्सरसश्च नर्तनैः गीतैः सुगा वाद्यधराश्च वादकैः स्तवैश्च विप्रा जयनिस्वनैर्गणाः तदद्भुतस्तोत्रसुवाद्यगीतिका जयादिनैकोत्सवमङ्गलस्वरान् श्रुत्वा स्वधाम्नोऽन्त्यजागतोचिरात् दृष्ट्वा महिषस्य जगाम विस्मयम् राजन्नाजकरं चर्म शुष्कं वृन्दावनेद्भुतं व्रजौकसां बहुतिथं बभूवा क्रीडगह्वरम् एतत् कौमारजं कर्म हरेरात्मा हि मोक्षणम् मृत्यो पौगण्डके बाला दृष्ट्वोचुर्विस्मिता व्रजे नैतद्विचित्रं मनुजार्भमायिनः परावराणां परमस्य वेदसा अघोऽपि यत्स्पर्शनधौतपातकः प्रापात्मसाम्यं त्वसतां सुदुर्लभम् सकृद्यदङ्गप्रतिमान्तराहिता मनोमयी भागवतीं ददौ गतिम् स एव नित्यात्मसुखानुभूत्यपि व्युदस्तमायोऽन्तर्गतो हि किं पुनः सूत उवाच इत्थं द्विजायादवदेव दत्तः श्रुत्वा स्वरातुश्चरितं विचित्रम् इत्थं द्विजायादवदेव दत्तः श्रुत्वा स्वरातुश्चरितं विचित्रं पप्रच्छ भूयोऽपि तदेव पुण्यं वैयासकिं यन्निगृहीतचेताः राजोवाच ब्रह्मन् कालान्तरकृतं तत्कालीनं कथं भवेत् यत्कौमारे हरिकृतं जगुः पौगण्डकेर्भकाः तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरो नूनमेतद्धरेरेव माया भवति नान्यथा वयं धन्यतमा लोके गुरोऽपि क्षत्रबन्धवः यत्पिबामो मुहुस्त्वत्तः पुण्यं कृष्ण कथामृतम् सूत उवाच इत्थं सपृष्टः स तु बादरायणेस्तस्मारितान्तर्हृताखिलेन्द्रियः कृच्छ्रात् पुनर्लब्धबहिर्दृशि शनैर्प्रत्याहतं भागवतोत्तमोत्तमा हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 12ोऽध्यायः। श्रीकृष्णार्पणमस्तु।